ऊर्ध्वमूलम् अधशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधोश्चोर्ध्वं प्रसितास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्त न चादिर् न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत् परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये। यत प्रवृत्ति प्रसिता पुराणी निर्वाणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्तमूढा पदमव्ययं तत्। न तद्भासयते सूर्यं न शशाङ्क न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूत सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यद् अवाप्नोति यच्चाप्युत्क्रमतेश्वर गृहीत्वैतानि संयाति वायुर्गन्धा निराशयात्। श्रोत्रं चक्षु स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञान चक्षुषः। यतन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यतन्तप्रकृतात्मानो नैनं पश्यन्ति तसः। यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेज विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोम भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापान समायुक्त पचं मन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तो स्मृतिर्ज्ञानम् अपोहनं च। वेदैश्च सर्वैः अहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहम्। द्वाविमौ पुरुषो लोके खरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कुटस्थ अक्षर उच्यते। उत्तम पुरुषस्त्वन्न परमात्मेत्युदारतः यो लोकोऽयमाविश्य विभर्तव्य ईश्वरः। यस्माक्षरम् अतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथित पुरुषोत्तमः। यो मामेवम् असहमूढ जानाति पुरुषोत्तमम् स सर्वविद भजति मां सर्वभावेन भारत। इति गुच्छतमं शास्त्रम् इदमुक्तं मया नघ। एतद् बुद्ध्या बुद्धिमान् स्यात् कृतकृत्यश्च भारत। इति श्रीमहाभारते शतसहस्रं संहितायां ऐतिहासिकं विश्वपर्वणि श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्याय। ओम जदक्षरं परिभ्रष्टं
मत्ताहिनं च यद् भवेत् पूर्णं भवति तत्सर्वं तत्प्रसादात् सुरेश्वरः। ओम तत्सत् ओम तत्सत् ओम तत्सत्।